Spine straight, close your eyes, take a deep breath in and exhale. Take a deep breath in and exhale. A deep breath in, hold that breath. Oh, oh. ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदान्त विद्यास्थानेभ्य एव च ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधना बोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयात् भारत पङ्कजं कलिमलप्रध्वंसि न श्रेयसे। धर्मशास्त्रमिदं पुण्यम् अर्थशास्त्रमिदं परम् मोक्षशास्त्रमिदं प्रोक्तम् व्यासेनामितबुद्धिना भारतं सर्वशास्त्राणाम् उत्तमं भरतर्षभ सम्प्रत्याचक्ष्यते चेदम् तथा श्रोष्यन्ति चापरे। Pranams to the Lord. Pranams to all the Mahatmas present in tonight's Mahabharat session. So we are doing Adi Parva only still, and we have reached its 9th chapter to begin. First 8 chapters we have completed. We had taken extra bit last time to somehow complete even the 8th chapter. So let's dive into 9th chapter straight away. We should be completing 9th. We should be completing 10th also today. 10th is very short. Hopefully 11th also. I'm not sure whether 12th also. Okay, so big plans are there. Chapters are small, and let's have that small joy of completing the chapter. That gives, okay, this much portion is done of such a it's like a vast infinite ocean of scripture that we are holding in hand, and in that these small waves that come, which we just like to tag along and feel a fulfillment. Okay, at least this much of Mahabharata in Sanskrit we have read. Okay. Yes, my sweetu, I'm so happy to see you. So I won't miss this chance. I'll grab as much as I can of you. And your brother's also going to join to chant later, right? Okay. So then I'll divide the chapter along accordingly. Let's start. So this is a Paulama Parva and story of Ruru is happening. Okay. Teshu tatropavishteshu तेषु तत्रोपविष्टेषु ब्राह्मणेषु महात्मसुः ब्राह्मणेषु महात्मसु ब्राह्मणेषु महात्मसु रुरुषुश्च there is shakara, yeah, रुरुषुश्चक्रोश गहनम् रुरुचुक्षुरो
Rurushush, Shagahanam. Rurushush Chukrosha. Rurushuk. Rurushukro. Shagahanam. So I don't say a dirgharu, it is a hasvaru. Rurushush, then Chukrosha. Rurushush. Rurushuchukro. Shagahanam. Vanangatvati dukkhitaha. Vanangatvaati dukkitaha. Read it. तेषु तत्रोपविष्टेषु ब्राह्मणेषु महात्मसु Rurushush, रुरुषक्चुक्रोशगहनम् Rurush, sorry, Rurush Chukrosha. Ah, that's why I was thinking why there is a problem. It's not like that. It is Rurush, Rurush, Rurush Chukrosha Gahanam. It's that way. I'm so sorry. रुरुश्चुक्रोशगहनम् वनं गत्वाति दुःखिता Dukhitaha Visarga. दुःखितः Correct. While the noble Brahmins, we didn't say the Sautiruvacha. Let us do the verse again. Sautiruvacha, Teshu Tatropavisteshu, Brahmaneshu Mahatmasu, Rurushchukrosha Gahanam, Vanangatvati Dukkhitaha. Do it from Sautiruvacha. सौतिरुवाच तेषु तत्रोपविष्टेषु ब्राह्मणेषु महात्मसु रुरुश्चुक्रोशगहनम् वनं गत्वाति दुःखितः Right, excellent. Sauti replied, while the noble Brahmanas were sitting around the dead body, Ruru, much aggrieved, retired into a deep forest and wept aloud. Sautiruvacha, Teshu Tatropavisteshu, Brahmaneshu Mahatmasu, Rurushchukrosha Gahanam, Vanangatvati Dukkhitaha, Shokena Sotha. शोकेनाभिहतः सोऽथ विलपन् करुणं बहु विलपन् करुणं बहु अब्रवीद्वचनं शोचन् अब्रवीद्वचनं शोचन् प्रियां स्मृत्वा प्रमद्वराम् प्रियां स्मृत्वा परं द्वराम् प्रमद not परम प्रमद प्रमद्वराम् शो शोकेनाभिहतः सोऽथ विलपन् करुणं बहु अब्रवीद्वचनं शोचन् प्रियां स्मृत्वा परं प्रमद्वराम् Correct. Overwhelmed with grief, he indulged in much piteous lamentations. Remembering his beloved Pramadvara, he thus lamented in grief. शोकेनाभिहतः सोऽथ विलपन् करुणं बहु अब्रवीद्वचनं शोचन् प्रियां स्मृत्वा प्रमद्वरां शेते सा भुवि तन्वङ्गी एते सा भुवि तन्वङ्गी मम शोकविवर्धिनी मम शोकविवर्धिनी बान्धवानां च सर्वेषाम् बान्धवानां च सर्वेषां किन्नु दुःखमतः परम् किं नु दुःखमतः परम् शेते सा भुवि तन्वङ्गी मम शोकविवर्धनी बान्धवानां च सर्वेषां किनु किन्नु दुःखमतः परम् not किन्नु किं नु दुःखमतः परम् and then shete sabhuvi tanvangi, after that what is that pada? Read that, mama. मम शोकविवर्धनी Vivardhini, not dhani. Say vivardhini.
Read that one. शेते सा भुवि तन्वङ्गी मम शोकविवर्धिनी Alas, the slender-bodied beauty who increases my grief is now lying on the bare ground. What can be more painful than this to all her friends? Shete sa bhuvi tanvangi mama shoka vivardhini bandhavanam cha sarvesham kinnu dukkhamatah param yadi dattam tapastaptam यदि दत्तं तपस्तप्तं पुनवो va maya yadi पुरवो वा मया यदि सम्यगाराधितास्तेन सम्यगाराधितास्तेन सञ्जीवतु मम प्रिया सञ्जीवतु मम प्रिया यदि दत्तं तपस्तप्तं पुरवो वा मया यदि सम्यगाराधितास्तेन सञ्जीवतु मम प्रिया. Very good. If ever I have bestowed charity, if ever I have observed penances, if ever I have showed respect to my superiors, let the merits of these acts restore to life my beloved one. Yadi dattam tapastaptam guravo va maya yadi samyagaradhitasthena sanjeevatu mama priya यथा च जन्म प्रभृति यथा च जन्म प्रभृति यतात्मा हन्धृतव्रतः यतात्माहं धृतव्रतः प्रमद्वरा तथा ह्येषा प्रमद्वरा तथा ह्येषा समुत्तिष्ठत्तु भामिनी समुत्तिष्ठत्तु भामिनी समुत्तिष्ठतु भामिनी समुत्तिष्ठतु भामिनी यथा च जन्म प्रभृति यतात्माहं धृतव्रतः प्रमद्वरा यथा ह्येषा समुत्तिष्ठतु भामिनी. प्रमद्वरा तथा and not yatha and samuttisthatu tha mahaprana. Say that second line. प्रमद्वरा यथा ह्येषा Not yatha, my dear. Tatha. प्रमद्वरा तथा ह्येषा समुत्तिष्ठतु भामिनी. Perfect. If ever I have controlled my passions from my birth, if ever I have stuck to my vows, let the beautiful Pramadvara rise from the ground. Yatha cha janma prabhriti yatatma handhritavratah Pramadvara tatha hesha samuttishtatu bhamini evallalapyatastasya एवल्लालप्यतस्तस्य भार्यार्थे दुःखितस्य च भार्यार्थे दुःखितस्य च देवदूतस्तदाभ्येत्य देवदूतस्तदाभ्येत्य वाक्यमाहरुरुं वाक्यमाहरुरुवने एवल्लालप्यतस्तस्य भार्योऽर्थे दुःखितस्य च देवदूतस्तदाभ्येत्य वाक्यमाहरुरुवने. Very good. While he was thus lamenting in sorrow for the loss of his bride, a heaven's messenger came to him in the forest and addressed him thus. Evallalapyatastasya bharyarthe dukkhitasya cha
देवदूतस्तदाभ्येत्य वाक्यमाहरुरुं वने देवदूत उवाच देवदूत उवाच अभिधत्से ह यद्वाचा अभिधस् धत्से अभिधत्से हयद्वाचा रुरो दुःखेन तन्मृषा क्रूरो दुःखेन तन्मृषा यतो मर्त्यस्य धर्मात्मन् यतो मर्तस्य धर्मात्मन् मर्तस्य न मर्त्यस्य यतो मर्त्यस्य धर्मात्मन् so we have to not start with na, we have to start with आयुरस्ति गतायुषः आयुरस्ति गतायुषः देवदूत उवाच अभिधत्से हयद्वाचा रुरो दुःखेन तन्मृषा यतो मर्त्यस्य धर्मात्मन् आयुरस्ति गतायुषः The Devaduta said, O Ruru, the words that you are uttering in grief have no effect. For, O noble-minded Rishi, one belonging to this world whose days are run out cannot come back to life again. Devaduta uvacha abhidhatse hayadvacha ruro dukkhena tanmrisha yato martyasya dharmatman ayurasti gatayushah. So, it will be Ayurus. गतायुरेषा कृपणा गतायुरेषा कृपणा गन्धर्वाप्सरसो सुता गन्धर्वाप्सरसोऽसुता तस्माच्छोके मनस्तात तस्माच्छोके मनस्तात मा कृता मा कृथास्त्वं कथञ्चन मा कृथास्त्वं कथञ्चन गतायुरेषा कृपणा गन्धर्वाप्सरसो स्परसोऽसुता तस्माच्छोके मनस्तात मा कृथास्त्वं कथञ्चन This poor child of the Gandharva and the Apsara has her days run out. Therefore, O child, do not give yourself up to grief. Gatayuresha krupana Gandharvapsaraso suta tasmachoke manastat ma krithastvang kathanchana upayashchatra vihitaha उपायश्चात्र विहितः पूर्वं देवैर्महात्मभिः पूर्वं देवैर्महात्मभिः संयदीच्छसि कर्तुं त्वम् संयदीच्छसि कर्तुं त्वं प्राप्स्यसीह प्रमद्वरान् प्राप्स्यसीह प्रमद्वराम् उपायश्चात्र विहितः पूर्वं देवर्महात्मभिः तं यदीच्छसि कर्तुं त्वं प्राप्स्यसि अपरं प्रमद्वराम्. Good. The great deities, however, have provided beforehand a means. If you comply with it, you may get back your Pramadvara. Upayashchatra vihitaha पूर्वं देवैर्महात्मभिः तय्यदीच्छसि कर्तुं त्वं प्राप्स्यसीह प्रमद्वराम्. One more, last one for you, Anika. रुरुरुवाच रुरुरुवाच क उपायः कृतो देवैः उपायः
कृतो देवैः ब्रूहि तत्त्वेन खेचर। ब्रूहि तत्त्वेन खेचर। करिष्येऽहं तथा श्रुत्वा करिष्येऽहं तथा श्रुत्वा ज्ञातुमर्हति मां भवान्। त्रातुमर्हति मां भवान्। रुरुरुरुरुरुरुवाच कौपय कृतो दैवैः भूयि तत्त्वेन खेचर। Again. करिष् कौपय कौपाय कृतो देवैः ब्रूहि तत्त्वेन खेचर। करिष्येऽहं तथा श्रुत्वा त्रातुमर्हति मां भवान्। Excellent. Thank you, Anika. O messenger of heaven, tell me, what means have been provided beforehand by the deities? Tell me in full, so that I may comply with it. You should save me. रुरुरुवाच कौपाय कृतो देवैः ब्रूहि तत्त्वेन खेचर करिष्येऽहं तथा श्रुत्वा त्रातुमर्हति मां भवान्. Hari Om. Anish, let's start with you. देवदूत उवाच देवदूत उवाच आयुषोर्धं प्रयच्छत्वं आयुषोर्ध्वं प्रयच्छत्वं कन्यायै भृगुनन्दन कन्यायै भृगुनन्दन। एवमुत्थास्यतिरुरोः एवमुत्थास्यति नो विसर्ग नो विसर्ग एवमुत्थास्यतिरुरो एवमुत्थास्यति रुरो तव भार्या प्रमद्वरा तव भार्या प्रमद्वरा। देवदूत उवाच आयुषोर्धं प्रयच्छत्वं कन्यायै भृगुनन्दन। एवमुत्थास्यति रुरो तव भार्या प्रमद्वरा। O descendant of Bhrigu, give up half of your own life to your bride, and O Ruru, your Pramadvara will then rise from the ground. Devaduta uvacha Ayushordham prayachatvam Kanyayai Bhrigunandana Evamutthasyati Ruro Tava Bharya Pramadvara Rururuvacha रुरुरुवाच आयुषोर्धं प्रयच्छामि आयुषोर्धं प्रयच्छामि कन्यायै खेचरोत्तम कन्यायै खेचरोत्तम। शृङ्गाररूपाभरणा शृङ्गाररूपाभरणा समुत्तिष्ठतु मे प्रिया समुत्तिष्ठतु मे प्रिया। रुरुरुवाच आयुषोर्धं प्रयच्छामि कन्यायै खेचरोत्तम। शृङ्गाररूपभा शृङ्गाररूपाभरणा समुत्तिष्ठतु मे प्रिया। Guru said, O best of heaven's messengers, I give up half of my life to my bride. Let my beloved one rise in the beautiful form decked with ornaments. Rururuvacha Aishordham Prayachami Kanyayai Khecharottama Shringar Pabharana Samuttishtatu Me Priya Sautiruvacha रौतिरुवाच ततो गन्धर्वराजश्च ततो गन्धर्वराजश्च देवदूतश्च सत्तमौ देवदूतश्च सत्तमौ धर्मराजमुपेत्येदम् धर्मराजमुपेत्येवम् नित्येदम् धर्मराजमुपेत्येदम् वचनं प्रत्यभाषताम् वचनं प्रत्यभाषताम्। सौतिरुवाच
ततो गन्धर्वराजश्च देवदूतश्च सत्तमौ धर्मराजमुपेत्येदम् वचनं प्रत्यभाषताम्. King of the Gandharvas and the greatly qualified messenger of heaven both went to the deity Dharma and addressed him thus. Sautiruvacha tato Gandharvarajascha devadutascha sattamau dharmarajamupetyedam vachanam pratyabhashatam. Sauti had said, Dharmarajayushordhena धर्मराजायुषोर्धेन और भार्या प्रमद्वरा गुरोर्भाया गुरोर्भार्या प्रमद्वरा समुत्तिष्ठतु कल्याणी समुत्तिष्ठतु कल्याणी ऋतैवं यदि मन्यसे देवै यदि मन्यसे धर्मराजायुषोर्धेन रुरोर्भार्या प्रमद्वरा समुत्तिष्ठतु कल्याणी मृतैवं यदि मन्यसे. O King Dharma, if it please you, let the beautiful bride of Ruru, Pramadvara, who is dead, rise up, endued with half of Ruru's life. धर्मराजायुषोर्धेन रुरोर्भार्या प्रमद्वरा समुत्तिष्ठतु कल्याणी मृतैवं यदि मन्यसे. धर्मराज उवाच धर्मराज उवाच प्रमद्वरां रुरोर्भार्या प्रमद्वरां रुरोर्भार्यां देवदूत यदीच्छसि देवदूत यदीच्छसि उत्तिष्ठत्वायुषोर्धेन उत्तिष्ठत्वायुषोर्धेन रुरोरेव समन्विता रोरेव समन्विता. धर्मराज उवाच प्रमद्वरां रुरोर्भार्यां देवदूत यदीच्छसि उत्तिष्ठत्वायुषोर्धेन रुरोरेव समन्विता. Dharmaraja said, O messenger of heaven, if it be your wish, let the bride of Ruru Pramadvara rise up, endued with half of Ruru's life. धर्मराज उवाच प्रमद्वरां रुरोर्भार्यां देवदूत यदीच्छसि उत्तिष्ठत्वायुषोर्धेन रुरोरेव समन्विता. सौतिरुवाच सौतिरुवाच एवमुक्ते ततः कन्या एवमुक्ते ततः कन्या सोदतिष्ठत् प्रमद्वरा कोदतिष्ठत् प्रमद्वरा रुरोस्तस्यायुषोर्धेन तस्यायुषोर्धेन सुप्तेव वरवर्णिनी. Can you repeat सुप्तेव again? Yeah, सुप्तेव Okay. सुप्तेव वरवर्णिनी. सौतिरुवाच एवमुक्ते ततः कन्या सोदतिष्ठत् प्रमद्वरा रुरोस्तस्यायुषोर्धेन सुप्तेव वरवर्णिनी. When Dharma thus spoke, the beautiful Pramadvara, the betrothed bride of Ruru, rose up as from a slumber with a half of Ruru's life. सौतिरुवाच एवमुक्ते ततः कन्या सोदतिष्ठत् प्रमद्वरा रुरोस्तस्यायुषोर्धेन सुप्तेव वरवर्णिनी. एतद्दृष्टं भविष्येहि एतद्दृष्टं भविष्येहि रुरोरुत्तमतेजसः रोरुत्तमतेजसः आयुषोति प्रवृद्धस्य आयुषोऽतिप्रवृद्धस्य आर्यार्थेर्धम् आर्यार्थेर्धम लुप्यत
भार्यार्थेऽर्धमलुप्यत भार्यार्थेऽर्धमलुप्यत एतद्दृष्टं भविष्येहि रुरोरुत्तमतेजसः आयुषोऽति प्रवृद्धस्य भार्यार्थेऽर्ध भार्यार्थेऽर्धमलुप्यत. Correct. It was seen afterwards that the bestowal of half of his own life to resuscitate his bride by Ruru of long life led to a curtailment of his own life. एतदृष्टं भविष्येहि रुरोरुत्तमतेजसः आयुषोऽति प्रवृद्धस्य भार्यार्थेऽर्धमप्लुप्यत तत इष्टे हनितो तयोः तत इष्टे हनितयोः पितरौ चक्रतुर्मुदा पितरौ चक्रतुर्मुदा विवाहन्तौ चरे माते विवाहन्तौ चरे माते परस्परहितैषिणौ परस्परहितैषिणौ तत इष्टे हनितयोः पितरौ चक्रतुर्मुदा विवाहन्तौ चरे माते परस्परहितैषिणौ. Thereupon their fathers gladly married them off with due rites, and the couple passed their days devoted to each other. ततैष्ठे हनितयोः पितरौ चक्रतुर्मुदा विवाहन्तौ चरे माते परस्परहितैषिण्यौ सलब्ध्वा दुर्लभां भार्याम् सलब्ध्वा दुर्लभां भार्याम् पद्मकिञ्जल्कसुप्रभाम् पद्मकिञ्जल्कसुप्रभाम् रतञ्चक्रे विनाशाय रतञ्चक्रे विनाशाय जिह्मगानान्धृतव्रतः जिह्मगानान्धृतव्रतः सलब्ध्वा दुर्लभां भार्यां पद्मकिञ्जल्कसुप्रभां व्रतं चक्रे विनाशाय जिह्म जिह्मगानां धृतव्रतः. Thus having obtained a wife, difficult to be obtained, who was beautiful and bright as the filaments of the lotus, the rishi of hard austerities, Ruru, made a vow to destroy the serpent race. Salabdhva durlabham bharya padmakinjalka suprabha व्रतं चक्रे विनाशाय जिह्मगानान्धृतव्रतः. The last verse for you, Anish. Sadrishtva jimhagan sarvan. सदृष्ट्वा जिह्मगान् सर्वान् Yeah, sarvan, no ending. तीव्रकोपसमन्वितः तीव्रकोपसमन्वितः अभिहन्ति यथा सत्वम् अभिहन्ति यथा सत्त्वम् गृह्य प्रहरणं सदा ह्यप्रहरणौ सदा सदृष्ट्वा जिह्मगान् सर्वान् तीव्रकोपसमन्वितः अभिहन्ति यथा सत्त्वम् गृह्य प्रहरणौ सदा. Thank you, Anish. Very well done. Whenever he saw a snake, he was filled with great anger and he always killed it with a weapon. Sadrishtva jimhagan sarvan तीव्रकोपसमन्वितः अभिहन्ति यथा सत्वं गृह्य प्रहरणं सदा. Hari Om Arjun. Let's start. We'll do these 3 verses, complete the chapter, and then go ahead and do the whole 10 chapter. You'll get 1 verse extra, but it's okay, but we'll do the whole chapter then. There are 8 verses there. Sakadaachidvanam vipraha सकदाचिद्वनं विप्रः rurubhyagamah rurubhyagamन्महत्. रुरुरभ्यागमन् Yeah, rururabhyagamन्महत्. रुरुरभ्यागमन्महत् शयानं तत्र चापश्यत्
शयानं तत्र चापश्यत् डुण्डुभं वयसान्वितम् दुन्दुभं वयसान्वितम् स कदाचिद्वने विप्रः रुरुरभ्यागमन् महत् शयानं तत्र चापश्यत् दुन्दुभं वयसान्वितम् One day the Brahmana Ruru entered into a very large forest. He saw an old Dundubha snake lying on the ground. स कदाचिद्वनं विप्रः रुरुरभ्यागमन् महत् शयानं तत्र चापश्यत् डुण्डुभं वयसान्वितं तत उद्यम्य दण्डं सः विसर्ग तत उद्यम्य दण्डं सः कालदण्डोपमं तदा कालदण्डोपमं तदा जिघांसुः कुपितो विप्रः जिघांसुः कुपितो विप्रः तमुवाचाथ डुण्डुभः तमुवाचाथ डुण्डुभः स कदा तद उद्यम्य दण्डं सः कालदण्डोपमं तदा जिघांसुः कुपितो विप्रः तमुवाचाथ डुण्डुभः Drink your water now. Thereupon, with the intention of killing it, Ruru raised his staff in anger, a staff like the staff of death. The Dundubha then said to the angry Brahmana, Tato udyamya dandam saha kaladandopamam tada jighamsu kupito vipraha tamuvachata Dundubha naparadhyami te kinchit. The ending. नापराध्यामि ते किञ्चित् अहमद्य तपोधन अहमद्य तपोधन संरम्भाच्च किमर्थं माम् सौरम्भाच्च किमर्थं माम् अभिहंसिरुषान्वितः अभिहंसिरुषान्वितः नापराध्यामि ते किञ्चित् अहमद्य तपोधन सौरम्भाच्च किमर्थं माम् अभिहंसिरुषान्वितः O Rishi, I have done you no harm. Why should you kill me in anger? नापराध्यामि ते किञ्चित् अहमद्य तपोधन संरम्भाच्च किमर्थं माम् अभिहंसिरुषान्वितः. So the chapter 10 continues, same Paulama Varga, and now there is this dialogue between Ruru and Dundubha. Rururuvacha रुरुरुवाच मम प्राणसमा भार्या मम प्राणसमा भार्या दष्टासीत् भुजगेनः दष्टासीत् भुजगेनः तत्र मे समयो घोरः तत्र मे समयो घोरः आत्मनोरगवैकृतः. आत्मनोरगवैकृतः One more verse. भुजङ्गं वै सदा हन्याम् भुजङ्गं वै सदा हन्याम् यय्यं पश्येयमित्युत यय्यं पश्येतमित्युत ततोऽहं त्वां जिघांसामि ततोऽहं त्वां जिघांसामि जीवितेनाद्य मोक्ष्यसे जीवितेनाद्य मोक्ष्यसे भुजङ्गं वै मम रुरुरुवाच मम मम प्राणसमा भार्या दुष्टासीत् भुजगे दष्टा not दुष्टा. दष्टासीत् भुजगेनः तत्र मे समयो घोरः आत्मनोरगवैकृतः भुजङ्गं वै सदा हन्याम् यय्यं पश्येत्यमित्युत ततोऽहं त्वां पश्येयमित्युत not पश्येत. भुजङ्गं वै सदा हन्यां यय्यं पश्येयमित्युत ततोऽहं त्वां जिघांसामि जीवितेनाद्य मोक्ष्यसे. Ruru said, my wife who was as dear to me as my life
was bitten by a snake, on which I took, O snake, a fearful vow, namely that I would kill every snake that I might meet with. Therefore, I shall strike you, and you shall be deprived of your life. रुरुरुवाच मम प्राणसमाभार्या दष्टासीत् भुजगेनः तत्र मे समयो घोरः आत्मनोरगवैकृतः भुजङ्गं वै सदा हन्याम् यं पश्येयमित्युत ततोऽहं त्वां जिघांसामि जीवितेनाद्य मोक्षसे डुण्डुभौवाच दुभौवाच Two verses. अन्येते भुजगा ब्रह्मन् अन्येते भुजगा ब्रह्मन् ये दशन्तीह मानवान् ये दशन्तीह मानवान् टुण्डुभान हि गन्धेन दुन्दुभान हि गन्धेन न त्वं हिंसितुमर्हसि न त्वं हिंसितुमर्हसि एकानर्थान् पृथगर्थान् एकानर्थान् पृथगर्थान् एकदुःखान् पृथक् सुखान् एकदुःखान् पृथक् सुखान् दुण्डुभान् धर्मविद्भूत्वा दुन्दुभान् धर्मविद् भूत्वा न त्वं हिंसितुमर्हसि न त्वं हिंसितुमर्हसि दुन्दुभौवाच अन्येते भुजगा ब्रह्मन् ये दशन्तीह मानवान् दुन्दुभान हि गन्धेन न त्वं हिंसितुमर्हसि एकानर्थान् पृथगर्थान् एकदुःखान् पृथक् सुखान् दुन्दुभान् धर्मविद् भूत्वा न त्वं हिंसितुमर्हसि. Very good. O Brahmana, there are other snakes which bite man. The Dundubhas are only snakes in name. Therefore, you should not kill the Dundubhas. Subject to the same calamity, but not sharing the same good fortune. Being same in woe, but different in joy. You should not kill the Dundubhas. Being a knower of right and wrong. डुण्डुभौवाच अन्ये च भुजगा ब्रह्मन् ये दशन्तीह मानवान् डुण्डुभान हि गन्धेन न त्वं हिंसितुमर्हसि एकानर्थान् पृथगर्थान् एकदुःखान् पृथक् सुखान् डुण्डुभान् धर्मविद् भूत्वा न त्वं हिंसितुमर्हसि सौतिरुवाच सौतिरुवाच इति श्रुत्वा वचस्तस्य इति श्रुत्वा वचस्तस्य जगस्य रुरुस्तदा भुजगस्य रुरुस्तदा नावधीत् भयसंविघ्नम् आवधीद्भयसंविघ्नम् ऋषिं मत्वाथ डुण्डुभम् ऋषिं मत्वा तदुन्दुभम् मत्वाथ सौति ऋषिं मत्वाथ डुण्डुभम् सौतिरुवाच इति श्रुत्वा वचस्तस्य भुजगस्य रुरुस्तदा नावधीत् भयसंविघ्नम् ऋषिं मत्वाथ डुण्डुभम्. Sauti said, hearing those words of the snake and seeing that the snake was really of the Dundubha kind and that it was terribly frightened, Ruru did not kill it, thinking that it is a rishi. सौतिरुवाच इति श्रुत्वा वचस्तस्य भुजगस्य रुरुस्तदा नावधीत् भयसंविघ्नम् ऋषिं मत्वाथ डुण्डुभम् उवाच चैन. Oh, there was another one for him. No, I should have done that. Never mind. उवाच चैनं भगवान् उवाच चैनं भगवान् रुरुः संशमयन्निव गुरुः संशमयन्निव कामं मां भुजगब्रूहि कामं मां भुजगब्रूहि कोऽसि मां विक्रियाङ्गतः कोऽसि मां विक्रियाङ्गतः
उवाच चैनं भगवान् रुरुसंशमयन्निव कामं मां भुजगब्रूहि कोऽसि मां विक्रियाङ्गतः. Then Ruru, the possessor of 6 attributes, cheering up the snake, said to it, "Who are you? Tell me, O snake, that has been thus metamorphosed." Uvacha chainam bhagavan Ruru samshamayaniv kamam ma bhujagabruhi kosi mam vikriyangataha Dundubhavacha दुन्दुभौवाच aham puraruरो namna अहं पुरा रुरो नाम्ना ऋषिरासं सहस्रपा ऋषिरासं सहस्रपात् सोऽहं शापेन विप्रस्य मोहं शापेन विप्रस्य भुजगत्वमुपागतः भुजगत्वमुपागतः. दुन्दुभौवाच अहं पुरारुरो नाम्ना ऋषिरासं सहस्रपात् सोऽहं शापेन विप्रस्य भुजगत्वमुपागतः. O Ruru, I was formerly a rishi named Sahasrapat. It is by a curse of a Brahmana that I have become a snake. Dundubhavacha aham puraruro namna rishirasam sahasrapat soham shapena viprasya bhujagatvamupagatah rururuvacha रुरुरुवाच किमर्थं शप्तवान् क्रुद्धः किमर्थं शप्तवान् क्रुद्धः द्विजस्त्वां भुजगोत्तम द्विजस्त्वां भुजगोत्तम यन्तं चैव कालन्ते कियन्तं चैव कालन्ते वपुरेतद्भविष्यति वपुरेतद्भविष्यति. रुरुरुवाच किमर्थं शप्तवान् क्रुद्धः द्विजस्त्वां भुजगोत्तम कियन्तं चैव कालन्ते वपुरेतद्भविष्यति. Thank you, Arjun, so very much. What lovely reading by three of you. So nice. Let others finish their chances. Oh, what did you do? Yeah, let others finish their chances, and then if there is some more time, if you all are around, we'll have a second round. Yes. Thank you, Arjun. O best of snakes, why were you cursed by an angry Brahmana? And how long will your this body continue? Rururuvacha kimartham shaptavan kruddhaha dvijastvam bhujagottama kiyantan chaiva kalante vapure tadbhavishyati. So now chapter 11 continue. In chapter 11, this Paulama Parva continues, and now the story of Dundubha will come. Yes, Lalita Ma. All adults can raise hands, those who want to volunteer. So we'll go ahead with the 10 verses also for you. Dundubhavacha. दुन्दुभौवाच So we'll do in 2 sets of 2. Sakha babhuva me purvam. सखा बभूव मे पूर्वम् Khagamo nama vai. Khagamo nama vai dvijaha. खगमो नाम वै द्विजः Vrusham samshitavaat tata. वृषौ संशितवातात तपोबलसमन्वितः तपोबलसमन्वितः समया क्रीडता बाल्ये समया क्रीडता बाल्ये कृत्वा तार्णं भुजङ्गमम् कृत्वा तार्णं भुजङ्गमम् अग्निहोत्रे प्रसक्तस्तु अग्निहोत्रे प्रसक्तस्तु ईशितः प्रमुमोह वै भीषितः प्रमुमोह वै दुन्दुभौवाच सखा बभूव मे पूर्वम्
खगमो नाम वै द्विजः वृषं संशितवाक्तात तपोबलसमन्वितः समया क्रीडता बाल्ये कृत्वा तार्णं भुजङ्गमम् अग्निहोत्रे प्रसक्तस्तु भीषितः प्रमुमोह वै. Time, Dundubha said, in time gone by, I had a friend, a Brahmana by name Khagama. He was truthful and possessed spiritual powers by penances. When he was engaged in Agnihotra out of boyish frivolity, I made a snake of the blades of grass and tried to frighten him. He fainted away when he saw this mock snake. दुण्डुभवाच सखा बभूव मे पूर्वं खगमो नाम वै द्विजः वृषं संशितवाक्तात तपोबलसमन्वितः समया क्रीडता बाल्ये कृत्वा तार्णं भुजङ्गमम् अग्निहोत्रे प्रसक्तस्तु भीषितः प्रमुमोह वै लब्ध्वा स च पुनः संज्ञाम् लब्ध्वा स च पुनः संज्ञाम् मामुवाच तपोधनः मामुवाच तपोधनः निर्दहन्निव कोपेन निर्दहन्निव कोपेन सत्यवाक् संशितव्रतः सत्यवाक् संशितव्रतः यथा वीर्यस्त्वया सर्पः यथा वीर्यस्त्वया सर्पः कृतोऽयं मद्विभीषया कृतोऽयं मद्विभीषया तथा वीर्यो भुजङ्गस्त्वम् तथा वीर्यो भुजङ्गस्त्वम् मम शापात् भविष्यसि मम शापात् भविष्यसि लब्ध्वा स च पुनः संज्ञाम् मामुवाच तपोधनः निर्दहन्निव कोपेन सत्यवाक् संशितव्रतः यथा वीर्यस्त्वया सर्पः कृतोऽयं मद्विभीषया तथा वीर्यो भुजङ्गस्त्वं मम शापात् भविष्यसि. Recovering his senses, the truthful and penance performing Rishi exclaimed to me in anger, as you made a powerful mock snake to frighten me, you will yourself turn into a venomless serpent by my curse. लब्ध्वा स च पुनः संज्ञां मामुवाच तपोधनः निर्दहन्निव कोपेन सत्यवाक् संशितव्रतः यथा वीर्यस्त्वया सर्पः कृतोऽयं मद्विभीषया तथा वीर्यो भुजङ्गस्त्वं मम शापात् भविष्यसि तस्याहं तपसो वीर्यम् जानन्नासन् तपोधन वृषमुद्विग्नहृदयः तमो तमवोचमहं तदा तस्याहं तपसो One more. प्रणतः सम्भ्रमादेव प्रणतः सम्भ्रमादेव प्राञ्जलिः पुरतः स्थितः प्राञ्जलिः पुरतः स्थितः सखेति सहसेदन्ते सखेति सहसेदन्ते नर्मार्थं वै कृतं मया नर्मार्थं वै कृतं मया तस्याहं तपसो वीर्यं जानन्नासं तपोधन वृषमृद्विघ्नहृदयः तमवोचमहं तदा प्रणतः सम्भ्रमादेव प्राञ्जलिः पुरतः स्थितः सखेति सहसेदन्ते नमार्थं वै कृतं मया. Narmartham. O Rishi, I was well aware of the power of penances that he possessed.
Therefore, with an agitated heart, I addressed him thus, bending low and joining both hands. As I am your friend, I have done this only as a joke to make you laugh. तस्याहं तपसो वीर्यं जाननासन्तपोधन वृषमुद्विग्नहृदयः तमोवचमहं तदा प्रणतः सम्भ्रमादेव प्राञ्जलिः पुरतः स्थितः सखेति सहसेदन्ते नर्मार्थं वै कृतं मया क्षन्तुमर्हसि मे ब्रह्मन् क्षन्तुमर्हसि मे ब्रह्मन् चापोऽयं विनिवर्त्यता चापोऽयं विनिवर्त्यताम् सोऽथ मामब्रवीद् दृष्ट्वा सोऽथ मामब्रवीद् दृष्ट्वा वृषमुद्विग्नचेतसम् भृशमुद्विग्मनचेतसम् वृषम् उद्विग्न. भृशमुद्विग्न So विग्मनचेतसम् normal udvigna is the word. Vrusham udvigmana chet. Udvignam chetasa. Udvig. Vrusham. Vrushamudvignama chetasam. Vrushamudvigmana chet. Udvigmana word. Udvignam. I feel something wrong over there, but I'll have to check. We'll go by what's typed. Bhrushamudvigmana chetasam. भृशमुद्विग्मनचेतसम् Udvigna. We'll say udvignama instead of mana. Bhrushamudvignama chet. Bhrushamudvigmana. I'm not sure. So we'll go what is typed. I'm having a doubt over there. I'll mark it. And udvigna is the word actually, but it is not showing like that. Muhurushnam vinishvasya मुहुरुष्णं विनिश्वस्य सुसम्भ्रान्तस्तपोधनः सुसम्भ्रान्तस्तपोधनः नानृतं वै मया प्रोक्तम् नानृतं वै मया प्रोक्तम् भवितेदं कथञ्चन भाविदेदं कथञ्चन क्षन्तुमर्हसि मे ब्रह्मन् शापोऽयं विनिवर्त्यताम् सोऽथ मामब्रवीद् दृष्ट्वा भृशमुद्विग्मनचेतसम् मुहुरुष्णं विनिश्वस्य सुसम्भ्रान्तस्तपोधनः नानृतं वै मया प्रोक्तम् भविदेतं कथञ्चन. Give me a minute. I've just taken a dictionary to see. Give me a minute. You should, O Brahmana, pardon me and revoke your curse. Seeing me very much distressed, the ascetic was moved, and breathing hot and hard, he said, what I have said must happen. Kshantumarhasi me brahman shapoyam vinivartyatat soth mam abravid drishtva vrishamudvigmana chetasam muhurushnam vinishvasya susambhrantastapodhanaha नानृतं वै मया प्रोक्तं भवितेदं कथञ्चन यत्तु वक्ष्यामि ते वाक्यम् यत्तु वक्ष्यामि ते वाक्यम् शृणु तन्मे तपोधन शृणु तन्मे तपोधन श्रुत्या च हृदि ते वाक्यम् श्रुत्या च हृदि ते वाक्यम् इदमस्तु सदा नघ इदमस्तु सदा नघ
उत्पत्स्यतिरुरुर्नाम उत्पत्स्यतिरुरुर्नाम प्रमतेरात्मजः शुचिः प्रमतेरात्मजः शुचिः तं दृष्ट्वा शापमोक्षस्ते तं दृष्ट्वा शापमोक्षस्ते हविता न चिरादिव हविता न चिरादिव यत्तु वक्ष्यामि ते वाक्यम् शृणु तन्मे तपोधन श्रुत्याय हृदि ते वाक्यम् इदमस्तु सदा नघ उत्पत्स्यतिरुर्नाम प्रमतेरात्मजः शुचिः तं दृष्ट्वा शापमोक्षस्ते भविता न चिरादिव Lalitama. O ascetic, listen to what I say, and hearing it, O pious man, always keep it to your heart. When Ruru the Holy, the son of Pramati will appear, you will be immediately relieved of the curse on seeing him. यत्तु वक्ष्यामि ते वाक्यं शृणु तन्मे तपोधन श्रुत्या च हृदि ते वाक्यम् इदमस्तु सदा नघ उत्पत्स्यतिरुर्नाम प्रमतेरात्मजः शुचिः तं दृष्ट्वा शापमोक्षस्ते भविता न चिरादिव. Radha Krishnan ji for next set of 10 verses. Your camera is off. I can't highlight you. Oh, sorry. Yeah. Okay. So two verses will do. Sattvam rururiti khyataha. Sattvam rurudikhyataha. Rururiti khyataha. Sattvam rurudikhyataha. Pramateratmajopi cha. Pramateratmajopi cha. Swarupam pratipatyaham. Swarupam pratipatyaham. Adya vakshyami te hitam. Adya vakshyami te hitam. Sadaundhubam parityajya. Sadaundubham parityajya. Rupam viprarshabhastada. Rupam viprashabhastada. स्वरूपभास्वरं भूयः स्वरूपभास्वरं भूयः प्रतिपेदे महायशाः प्रतिपेदे महायशाः सत्त्वं रुरुरिदिख्यातः प्रमदेरात्मजोऽपि च स्वरूपं प्रतिपद्याहम् अद्य वक्ष्यामि ते हितम् सडौण्डुभं परित्यज्य रूपं विप्रशभस्तदा स्वरूपभास्वरं भूयः प्रतिपेदे महायशाः. You are the very Ruru, the son of Pramati. Now regaining my natural form, I shall speak some things for your benefit. That illustrious man and the best of the Brahmanas then left his snake body and attained his own form with original brightness. Sattvam rururiti khyataha pramateratmajopi cha swarupam pratipadyaham adya vakshyami te hitam sadaundubham parityajya रूपं विप्रर्षभस्तदा स्वरूपभास्वरं भूयः प्रतिपेदे महायशाः. इदं चोवाच वचनम् रुरुमप्रतिमौजसम् अहिंसा परमो धर्मः अहिंसा परमो धर्मः सर्वप्राणभृतां वर सर्वप्राणभृतां वर तस्मात् प्राणभृतः सर्वान् तस्मात् प्राणभृतः सर्वान् न हिंस्यात् ब्राह्मणः क्वचित्.
न हिंस्यात् ब्राह्मणः क्वचित् ब्राह्मणः सौम्य एवेह ब्राह्मणः सौम्य एवेह भवतीति परा श्रुतिः। भवतीति परा श्रुतिः इदं चोवाच वचनं रुरु रुरुम रुरुमप्रतिमौचसम् अहिंसा परमो धर्मः सर्वप्राणभृतां वर तस्मात् प्राणभृतः सर्वान् न हिंस्यात् ब्राह्मणः क्वचित् ब्राह्मणः सौम्य एवेह भवतीति परा श्रुतिः He then addressed Ruru of incomparable power, saying, O best of beings, the highest morality is not to hurt others. Therefore, Brahmana should never hurt any creature. The injunction of the Shruti is that a Brahman should always be mild. Idancho vacha vachanam Rurumapratimaujasam ahimsa paramo dharmaha sarva prana bhutam vara. Underline that phrase and keep, because we heard this phrase so many times, ahimsa paramo dharmaha. So now we get the reference, who said to whom and where. So it is that the Rishi, he is giving Upadesha to King Ruru, and that's where we get the reference. So please keep it in mind. Now probably you have some pencil or something, then later you use a marker, something to highlight some points. Where are we? Tasmat prana. Oh no, I finished reading. No. Tasmat prana bhutas sarvan nahimsat brahmana kvachet brahmana saumya eveha bhavati ti parashrutihi. Next. Veda vedanga vinnama वेदवेदाङ्गविन्नाम sarva bhuta bhaya pradaha सर्वभूताभयप्रदः himsa satyavachanam अहिंसा सत्यवचनम् क्षमा चेति विनिश्चितम् क्षमा चेति विनिश्चितम् ब्राह्मणस्य परो धर्मः ब्राह्मणस्य परो धर्मः वेदानां धारणापि च वेदानां धारणापि च क्षत्रियस्य हि यो धर्मः क्षत्रियस्य हि यो धर्मः स हि नेष्येत वै तव स हि नेष्येद वै तव वेदवेदाङ्गविन्नाम सर्वभूतभयप्रदः अहिंसा सत्यवचनं क्षमा चेति विनिश्चितम् ब्राह्मणस्य परो धर्मः वेदानां धारणापि च क्षत्रियस्य हि यो धर्मः स हि नेष्येद वै तव. learned in the Vedas and the Vedangas, and an inspirer of confidence in all creatures, kind to all, truthful and forgiving, and a great retainer of Vedas in memory, these are the natural duties of Brahmana. The natural duties of Kshatriya are not those of yours. Veda Vedanga Vinnama Sarva Bhuta Bhaya Pradaha Ahimsa Satyavachanam क्षमा चेति विनिश्चितम् ब्राह्मणस्य परो धर्मः वेदानां धारणापि च क्षत्रियस्य हि यो धर्मः स हि नेष्येत वै तव दण्डधारणमुग्रत्वम् प्रजानां परिपालनम् तदिदं क्षत्रियस्यासीत् तदिदं क्षत्रियस्यासीत् कर्म वै शृणु मे रुरो कर्म वै शृणु मे रुरो
जनमेजयस्य यज्ञेऽस्मिन् जनमेजयस्य यज्ञेऽस्मिन् सर्पाणां हिंसनं पुरा सर्पाणां हिंसनं पुरा परित्राणां च भीतानां परित्राणां च भीतानां सर्पाणां ब्राह्मणादपि सर्पाणां ब्राह्मणादपि दण्डधारणमुग्रत्वं प्रजानां परिपालनं तदिदं क्षत्रियस्यासीत् कर्म वै शृणु मे रुरो जनमेजयस्य यज्ञेऽस्मिन् सर्पाणां हिंसनं पुरा परित्राणां च भीतानां सर्पाणां ब्राह्मणादपि to be stern, to hold a rod for punishable, to rule the subjects are the natural duties of Kshatriya. Listen to me, O Ruru. In days of yore, the snakes were destroyed in the sacrifice of Janamejaya, but the terrified snakes were saved by a Brahmana. Dandadharanamugratvam prajanam paripalanam bhadidam kshatriyasyasit karma vaishunu meruro जनमेजयस्य यज्ञेऽस्मिन् सर्पाणां हिंसनं पुरा परित्राणां च भीतानां सर्पाणां ब्राह्मणादपि. Two more of the next chapter 1 verse. तपो वीर्यबलोपेतौ तपो वीर्यबलो पेतौ. Then they there is some mistake out over there. Under the there is a V, right? Balopeta dveva. Balopeta, if we do veva, Vedanga. Vedanga should be there. That is Vedanga Paragat. So there is definitely a typo over there. Vedanga has become Vedanga. Maybe it should be below Petau. Vedanga it should be. Okay. So below Petau is there. After that, you correct it as Vedanga. There is definitely because I cannot break it anyway. Below Petad, if we do, then Veva is not there and Vedanga is there. Vedanga. So there is clearly a typo over there. Vedanga Paragat. Not Veva, not Deva. Tapo Virya Balo Petad. So not Petav also, Petad. We'll make it like that. We'll make Tapo Virya Balo Petat Vedanga Paragat. So then it makes Panchami sense and Petat. Okay. Tapo Virya Balo Petat तपो वीर्यबलोपेतात् Vedanga Paragat वेदाङ्गपारगात् Astika Dvijamukhadvai आस्तिकाद्विजमुख्या द्वै Mukhyat Vai आस्तिकाद्विजमुख्याद्वै Sarpasatre Dvijottama सर्पसत्रे द्विजोत्तमा Ruruvacha रुरुवाच
कथं हिंसितवान् सर्पान् कथं हिंसितवान् सर्पान् स राजा जनमेजयः स राजा जनमे जयः सर्पा वा हिंसितास्तत्र सर्पावा हिंसितास्तत्र किमर्थं द्विजसत्तमा किमर्थं द्विजसत्तमा तपो वीरबलोपेदात् वेदाङ्गकारणात् Paragat? आस्तिगात् Did you say Paranat or Paragat? परगात् Hmm. वेद sorry तपो वीरबलोपेदात् वेदाङ्गपारगात् आस्तिकात् द्विजमुख्यास्त्वयि सर्पसत्रे द्विजोत्तमा रुरुवाच कथं हिंसतवान् सर्पान् स राजा जनमे जयः सर्पावा हिंसितास्तत्र किमर्थं द्विजसत्तमा Thank you, Radhakrishnan ji. It was by Astika, learned in Vedas and Vedangas and in mighty in spiritual powers. O best of Sururu said, O best of twice born, why did King Janamejaya become the destroyer of the snakes and how did he destroy them? Something is little not so right. तपो वीर्यबलोपेतात् वेदाङ्गपारगात् आस्तिकात् द्विजमुख्याद्वै सर्पसत्रे द्विजोत्तम. So 12th chapter we continue. रुरुरुवाच कथं हिंसितवान् सर्पान् स राजा जनमेजयः सर्पा वा हिंसितास्तत्र किमर्थं द्विजसत्तमा. लताजी, only one hand. I think there was somebody. Okay, I think Padmaji was there. Her hand is back. Okay, Padma was, yeah. Padmaji, you want to chant? Yes. Okay. Fine. Then let us extend the class if need be. Let's finish first your 10 verses and then see them. Okay. We'll do that one verse, then we will join two verses. Let's see whatever Lord wishes. Kimartham mokshitaschaiva किमर्थं मोक्षिताश्चैव पन्नगास्तेन धीमता पन्नगास्तेन धीमता आस्तिकेन द्विजश्रेष्ठ आस्तिकेन द्विजश्रेष्ठ श्रोतुमिच्छाम्यशेषतः. श्रोतुमिच्छाम्यशेषतः. Complete this. किमर्थं मोक्षिताश्चैव पन्नगास्तेन धीमता आस्तिकेन द्विजश्रेष्ठ श्रोतुमिच्छाम्यशेषतः. Why were they saved by wise Astika, the best of Brahmanas? I'm desirous of hearing all this. Kimartham mokshitaschaiva pannagastena dhimata astikena dvijashrestha shrotumichhamya sheshataha. Rishiruvacha ऋषिरुवाच रोष्यसि त्वं वृरो सर्वम् श्रोष्यसि त्वं रुरो सर्वम् आस्तिकचरितं महत् आस्तिकचरितं महत् ब्राह्मणानां कथयताम् ब्राह्मणानां कथयताम् इत्युक्त्वान्तरधीयत सौतिरुवाच रुरुश्चापि वनं सर्वम्
पर्यधावत् समन्ततः पर्यधावत् समन्ततः तं ऋषिन्नष्टमन्विच्छन् तं ऋषिन्नष्टमन्विच्छन् संश्रान्तोऽन्यपतद्भुवि संश्रान्तोऽन्यपतद्भुवि ऋषिरुवाच श्रोष्यसि त्वं रुरो सर्वम् आस्तिकचरितं महत् ब्राह्मणानां कथयतामे ब्राह्मणानां कथयताम् ब्राह्मणानां कथयताम् इत्युक्त्वान्तरधीयत सौतिरुवाच रुरुश्चापि वनं सर्वं पर्यधावत् समन्ततः तं ऋषिन्नष्टमन्विच्छन् संश्रान्तोऽन्यपतद्भुवि पतद्भुवि. Oruru, you will hear the important history of Astika from the Brahmanas. Saying this, he disappeared. Ruru rushed in search of the Rishi, but he did not find him in all the forest. Finding him not, he sat down on the ground, much fatigued. Rishiruvacha, Shroshyasi tvam ruro sarvam, Astikacharitam mahat, Brahmananam kathayatam, Ityuktvantaradhiyata, Sautiruvacha, रुरुश्चापि वनं सर्वं पर्यधावत् समन्ततः तं ऋषिन्नष्टमन्विच्छन् संश्रान्तोऽन्यपतद्भुवि समोहं परमं गत्वा नष्टसंज्ञ इवाभवत् ईशात् तदृशेर्वचनं तदृशेर्वचनं तथ्यम् चिन्तयानं पुनः पुनः लब्धो संज्ञोरुरुश्चायात् तदा चख्यौ पितुस्तदा पिता चास्य तदाख्यानम् पृष्टः सर्वन्यवेदयत् समोहं परमं गत्वा नष्टसंज्ञ इवाभवत् तदृशेर्वचनं तथ्यं चिन्तयानं पुनः लब्धसंज्ञोरुरुश्चायात् तदा चख्यौ पितुस्तदा पिता चास्य तदाख्यानं पृष्टः सर्वन्यवेदयत्. He felt himself confounded and seemed to lose his senses. He repeatedly pondered over the Rishi's words. Regaining his senses, he came home and asked his father to relate the history, and his father related to him the story. And over here, this Pauloma Parva is ending. Samoham paramam gatva nashtasajñaivaabhavat tadrishervachanan tathyam chintayanam punah labdhasamnyoruruschayat tada chakhyau pitustada pita chasya tadakhyanam prushtas sarvanyavedayat. Astika Parva starts in chapter 13. Shaunaka, from Shaunaka Vacha. We'll do 3 verses for you. And then we will do 2 verses. 3 plus 2. Kimar Shaunaka Uvacha. Kimartham Raja Shardulaha. Raja Janame Jayaha. Sarpasatrena Sarpanam. Gatontan tadvadasva me. Nikhilena yatha tattvam. Saute sarvam asheshataha.
सौते सर्वमशेषतः आस्ति कश्चित् द्विजश्रेष्ठः आस्ति कश्चित् द्विजश्रेष्ठः किमर्थं जयतां वरः किमर्थं जयतां वरः मोक्षयामास भुजगान् मोक्षयामास भुजगान् प्रदीप्ताद्वसुरेतसः प्रदीप्तात् वसुरेतसः तस्य पुत्रः स राजासीत् कस्य पुत्रः स राजासीत् सर्पसत्रय्य आहरत् सर्पसत्रय्य आहरत् स च द्विजातिप्रवरः स च द्विजातिप्रवरः तस्य पुत्रोऽभिधत्स्व मे कस्य पुत्रोऽभिधत्स्व मे शौनक उवाच किमर्थं राजशार्दूलः स राजा जनमेजयः सर्पसत्रेण सर्पाणां गतोऽन्तं तद्वत्तस्व मे निखिलेन यथा तत्त्वं सौते सर्वमशेषतः आस्ति कश्चित् द्विजश्रेष्ठः किमर्थं जयतां वरः मोक्षयामास भुजगान् प्रदीप्ताद्वसुरेतसः कस्य पुत्रः स राजासीत् सर्पसत्रय्य आहरत् स च द्विजातिप्रवरः कस्य पुत्रोऽभिधत्स्व मे. Does it end? I think. स च द्विजातिप्रवरः स च द्विजातिप्रवरः कस्य पुत्रोऽभिधत्स्व मे धत्स्व मे. Why did that best of kings, King Janamejaya, resolve to destroy the snakes in the snake sacrifice? O Sauti, tell us in full the story. Why did the best of the twice born Astika, the foremost of ascetics, rescue the snakes from the blazing fire? Whose son was the monarch who performed the snake sacrifice? Whose son was that best of the twice born who saved the snakes? Tell us this. शौनक उवाच किमर्थं राजशार्दूलः स राजा जनमेजयः सर्पसत्रेण सर्पाणां गतोऽन्तं तद्वदस्व मे निखिलेन यथा तत्त्वं सौते सर्वमशेषतः आस्ति कश्चित् द्विजश्रेष्ठः किमर्थं जयतां वरः मोक्षयामास भुजगान् प्रदीप्ताद्वसुरेतसः कस्य पुत्रः स राजासीत् सर्पसत्रय्य आहरत् स च द्विजातिप्रवरः कस्य पुत्रोऽभिधत्स्व मे. 2 more verses. सौतिरुवाच महदाख्यानमास्तीकम् यथैतत् प्रोच्यते द्विजः सर्वमेतदशेषेण शृणु मे वदतां वर. शौनक उवाच श्रोतुमिच्छाम्यशेषेण कथामेतां मनोरमाम् आस्तिकस्य पुराणर्षेः Oh, there's a visarga. Oh. आस्तिकस्य पुराणर्षेः ब्राह्मणस्य यशस्विनः सौतिरुवाच महदाख्यानमास्तिकं यथैतत् प्रोच्यते द्विजः सर्वमेतदशेषेण शृणु मे वदतां वर. शौनक उवाच श्रोतुमिच्छाम्यशेषेण कथामेतां मनोरमाम् आस्तिकस्य
पुराणशेः. Is it A there? पुराणर्षेः. One rekha is there. Or Refa? Oh, आस्तिकस्य पुराणर्षेः. I wrote over that, can't see. आस्तिकस्य पुराणर्षेः ब्राह्मणस्य यशस्विनः. Thank you, Lataji. Sauti said, O best of speakers, the story of Astika is very long. I shall relate it in full. O listen. And then Shaunaka said, I am desirous of hearing in detail the interesting story of Astika, the illustrious Brahmana. Sautiruvacha महदाख्यानमास्तीकं यथैतत् प्रोच्यते द्विजः सर्वमेतदशेषेण शृणु मे वदतां वर. शौनक उवाच श्रोतुमिच्छामि शेषेण कथामेतां मनोरमाम् आस्तिकस्य पुराणऋषेः ब्राह्मणस्य यशस्विनः. We have finished our time, but we'll do additional 10 more verses. Padmaji has raised her hand so that we'll complete. Actually, no Whoever- background noise was there. That's why I let my hand down. Is it still there? Mm, At the moment, I I don't don't hear, know. but if it's too disturbing, we can stop anytime. Okay, let's do 5 verses. When it is quiet, we'll give you the maximum and then we'll do 5 verses. Sautiruvacha Sautiruvaच itihāsamimam viprāha इतिहासमिमं विप्राः पुराणं परिचक्षते पुराणं परिचक्षते कृष्णद्वैपायन प्रोक्तम् कृष्णद्वैपायन प्रोक्तम् नैमिषारण्यवासिषु नैमिषारण्यवासिषु पूर्वं प्रचोदितः सूतः पूर्वं प्रचोदितः सूतः पिता मे लोमहर्षणः पिता मे लोमहर्षणः शिष्यो व्यासस्य मेधावी शिष्यो व्यासस्य मेधावी ब्राह्मणेष्विदमुक्तवान् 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 तस्मादहमुपश्रुत्य तस्मादहमुपश्रुत्य प्रवक्ष्यामि यथा तथम् प्रवक्ष्यामि यथा तथम् इदमास्तीकमाख्यानम् इदमस्ति कमाख्यानम् तुभ्यं शौनक पृच्छते तुभ्यं शौनक पृच्छते कथयिष्याम्यशेषेण कथयिष्याम्यशेषेण सर्वपापप्रणाशनम् सर्वपापप्रणाशनम् पापप्रणाशनम् आस्तिकस्य पिता ह्यासीत् आस्तिकस्य पिता ह्यासीत् प्रजापतिसमः प्रभुः प्रजापतिः प्रभुः ब्रह्मचारी यताहारः ब्रह्मचारी यताहारः तपस्युग्रे रतः सदा तपस्युग्रे रतः सदा जरत्कारुरिति ख्यातः जरत्कारुरिति ख्यातः ऊर्ध्वरेता महातपाः ऊर्ध्वरेता महातपाः सौतिरुवाच इतिहासमिमं विप्राः पुराणं परिचक्ष्यते कृष्णद्वैपायन प्रोक्तम् नैमिषारण्यवासिषु पूर्वं प्रचोदितः सूतः पिता मे लोमहर्षणः
शिष्यो व्यासस्य मेधावी ब्राह्मणेष्विदमुक्तवान् ब्राह्मणेष्विदमुक्तवान्. ब्राह्मणेष्विदमुक्तवान्. Shall I repeat that? No, no need. Go ahead because they are lost, lack of time. So, tasmadha. तस्मादहमुपश्रुत्य प्रवक्ष्यामि यथा तथम् इदमास्ति खमाख्यानम् Not astika, astika. इदमास्तिकमाख्यानम् तुभ्यं शौनक पृच्छते कथयिष्याम्यशेषेण सर्वपापप्रणाशनम् आस्तिकस्य पिता ह्यासीत् प्रजापतिसमः प्रभुः ब्रह्मचारी यताहारः तपस्युग्रे रतः सदा जरत्कारुरिति ख्यातः ऊर्ध्वरेता महातपाः. Sauti said, the Brahmanas call this history recited by Krishna Dvaipayana or Purana to the dwellers of Naimisharanya. It was formerly narrated by my learned father Lomaharshana, the disciple of Vyasa, as requested by Brahmanas. I was present at the time, O Shanaka. As you asked me, I shall recite it exactly as I had heard it. Listen to this all sin-destroying history. Astika's father was as powerful as the Prajapati. He was a brahmachari, always engaged in austere penances, regular in meals, a great rishi of controlled sexual desire. He was known by the name of Jaratkaru. Sautiruvacha इतिहासमिमं विप्राः पुराणं परिचक्षते कृष्णद्वैपायन प्रोक्तं नैमिषारण्यवासिषु पूर्वं प्रचोदितः सूतः पिता मे लोमहर्षणः शिष्यो व्यासस्य मेधावी ब्राह्मणेष्विदमुक्तवान् तस्मादहमुपश्रुत्य प्रवक्ष्यामि यथा तथम् इदमास्तिकवाख्यानम् तुभ्यं शौनक पृच्छते कथयिष्याम्यशेषेण सर्वपापप्रणाशनम् आस्तिकस्य पिता ह्यासीत् प्रजापतिसमः प्रभुः ब्रह्मचारी यताहारः तपस्युग्रे रतः सदा जरत्कारुरिति ख्यातः ऊर्ध्वरेता महातपाः. Next 5. यायावराणां प्रवरः यायावराणां प्रवरः धर्मज्ञः संशितव्रतः धर्मज्ञः संशितव्रतः स कदाचिन्महाभागः स कदाचिन्महाभागः तपोबलसमन्वितः तपोबलसमन्वितः चचार पृथिवीं सर्वाम् चचार पृथिवीं सर्वां यत्र सायं गृहो मुनिः यत्र सायं गृहो मुनिः तीर्थेषु च समाप्लावम् तीर्थेषु च समाप्लावम् कुर्वन्नटति सर्वशः कुर्वन्नटति सर्वशः चरन् दीक्षा महातेजाः चरन् दीक्षां महातेजाः दुश्चरामकृतात्मभिः दुश्चरामकृतात्मभिः वायुभक्षो निराहारः वायुभक्षो निराहारः शुष्यन्न निमिषो मुनिः शुष्यन्न निमिषो मुनिः इतस्ततः परिचरन् इतस्ततः परिचरन् दीप्तपावकसप्रभः दीप्तपावकसप्रभः अटमानः कदाचित् स्वान्
अटमानः कदाचित् स्वान् सददर्श पितामहान् तददर्श पितामहान् लम्बमानान् महागर्ते लम्बमानान् महागर्ते पादैरुर्ध्वैरवाङ्मुखान् पादैरुर्ध्वैर्वाङ्मुखान् पादैरूर्ध्वैरवाङ्मुखान् पादैरुर्ध्वै पादैः पादैरुर्ध्वै ऊर्ध्वैः अवाङ्मुखान् पादैरूर्ध्वैरवाङ्मुखान् पादैरुर्ध्वैरवाङ्मुखान् रवाङ्मुखा ऊर्ध्वैः अवाङ्मुखान् इट् इस् तानब्रवीत् दुष्ट्वैव तान् ब्रवीत् स दुष्ट्वैव तानब्रवीत् न ब्रवीत् इट्स् नाट् तान् ब्रवीत् तानब्रवीत् स दुष्ट्वैव जरत्कारुः पितामहान् जरत्कारुः पितामहान् एक्स्ट्रा that verse के भवन्तोऽवलम्बन्ते के भवन्तोऽवलम्बन्ते गर्ते ह्यस्मिन्नधोमुखाः गर्ते ह्यस्मिन्नधोमुखाः वीरणस्तम्भके लग्नाः वीरणस्तम्भके लग्नाः सर्वतः परिभक्षिते सर्वतः परिभक्षिते मूषकेन निगूढेन मूषकेन निगूढेन मूषकेन मू दीर्घ मूषकेन निगूढेन गर्तेऽस्मिन् नित्यवासिना गर्तेऽस्मिन् नित्यवासिना यायावराणां प्रवरः धर्मज्ञः संशितव्रतः स कदाचिन्महाभागः तपोबलसमन्वितः चचार पृथिवीं सर्वां यत्र सायं ग्रहो मुनिः तीर्थेषु च समाप्लावं कुर्वन्नटति सर्वशः चरन् दीक्षा महातेजा दुश्चरामकृतात्मभिः वायुभक्षो निराहारः शुष्यन्नन्निमिषो मुनिः इतस्ततः परिचरन् दीप्तपावकसमप्रभः अटमानः कदाचित् पावक सुप्रभा not समप्रभा दीप्तपावकसमप्रभः Sama is not there no my dear Saprabha इतस्ततः परिचरन् दीप्तपावकसप्रभः अटमानः कदाचित् स्वान् सददर्श पितामहान् लम्बमानान् महागर्ते पादैरूर्ध्वैरवाङ्मुखान् तानब्रवीत् स दुष्ट्वैव जरत्कारुः पितामहान् के भवन्तोऽवलम्बन्ते गर्ते ह्यस्मिन्नधोमुखाः वीरणस्तम्भके लग्नाः सर्वतः परिभक्षिते मूषकेन निगूढेन गर्तेऽस्मिन् नित्यवासिना मूषकेन निगूढेन गर्तेऽस्मिन् नित्यवासिना Thank you Patnaji मूषकेन निगूढेन गर्तेऽस्मिन् नित्यवासिना He was the foremost of Yayavaras
a man of rigid vows, highly religious and endowed with great ascetic powers. Once upon a time, this great ascetic, being Yatra Sayangraha, living in the place where night overtook him, roamed all over the world, bathed in many sacred waters, and visited many holy shrines. He practiced difficult austere penances, and feeding on air, remaining in fast, and renouncing sleep forever. He roamed over the world, as bright as blazing fire. He roamed about, and thus roving about, he one day saw his ancestors, hanging their heads down in great hole, their feet pointing upwards. On seeing them, Jaratkaru addressed his ancestors thus: "Who are you thus hanging in the hole, your heads downward, by a rope of the Virana fiber, which has been eaten by the rats that live secretly near this hole?" So we'll have to forcefully stop over here and we'll wait for the answer for the next week because this is already a 20-minute extended class. यायावराणां प्रवरः धर्मज्ञः संशितव्रतः स कदाचिन्महाभागः तपोबलसमन्वितः चचार पृथिवीं सर्वां यत्र सायं गृहो मुनिः तीर्थेषु च समाप्लावं कुर्वन्नटति सर्वशः चरन् दीक्षा महातेजाः दुश्चरामकृतात्मभिः वायुभक्षो निराहारः शुष्यन्ननिमिषो मुनिः इतस्ततः परिचरन् दीप्तपावकसप्रभः अटमानः कदाचित् स्वान् स ददर्श पितामहान् लम्बमानान् महागर्ते पादैरूर्ध्वैरवाङ्मुखान् तानब्रवीत् स दुष्ट्वैव जरत्कारुः पितामहान् के भवन्तोऽवलम्बन्ते गर्ते ह्यस्मिन्नधोमुखाः वीरणस्तम्भके लग्नाः सर्वतः परिभक्षिते मूषकेन निगूढेन गर्तेऽस्मिन् नित्यवासिना. With his immense krupa, we have finished so many chapters today, 9, 10, 11, 12 fully, and 13th exactly half we have finished. And next week, let's see what Lord has bestowed on us and how the story is progressing. Sometimes it's good to read the previous pages, just glance it so that you are one with story and suddenly it's not forgotten. Let's end today's session. Any doubts in pronunciation, please WhatsApp me anytime. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Krishnarpanamastu. Hari Om everyone. Thank you for joining. We'll see you in a while for Valmiki Ramayana session. Hari Om. Hari Om. Thank you. Thank you, Bakshaji. Hari Om. Thank you.